నేను ఇప్పుడు చెప్పబోయేవి ప్రత్యంగిర అధర్వణ రుక్కులు. యాం కల్పయంతే నోరయ క్రూరం కృత్య వధూమివ తాం బ్రహ్మణాపనిర్మః ప్రత్యక్షప్తారముచ్యతు. శేషాన్వాదీం గన్నవాదీం విషురూపాం భయంకరీం యప్రాహిణోద్వంతాం వితన్వా యోజయాసుభిః. येन दृष्टेह वाहासि प्रतिकूलमगायिनी तमे वेदो निवृत्यो सामस्मान् मृत्यो अनागतः. अभिवर्तस्य कर्तारन्यस्माभिरोचसा आयुरस्य निगृन्तस्त्वा प्रजाञ्च पुरुषादिनी यस्त्वा परुंषि सन्दतो रथस्येव विबुद्धिय तां गच्छ तत्र जनः अज्ञातस्तेऽञ्जनः योनः कृत्यैरणोस्तवस्यध्वन्योभिहिंसिति. तस्य त्वन्दोरिवोदग्नीतानो बुच्छस्य हेलिता भवा सर्वा ते वेलीमस्य तं पापकृत्वने हरस्वादित्वाञ्च कृत्ये मोक्षिष सस्य किञ्चन. यानः कस्य द्रुहरतिः मनसा व्यभिदधति दुरस्तो वान्तिकस्तो वा तस्य वृत्त्यामसकृभ. येनाधिकृत्ये प्रहिता दुद्धियस्मा जिगांसय तस्य व्यानस्य एरस्तो रसासनिः. योनो शिवानः बन्धानः परायान्ति परावतं तेद्धे वीरात्र्या कृत्यानो गमयास्वनुकृन्तये. यद्युपैषीद्विपद्यस्मान् यदि वैशीष्पति निरस्तेजो व्रजास्मभिः कर्तुराष्ट्रपतिगृहान्. यानस्य पादसापतो यस्यानस्य पातस्य पात् वृक्षमेव विद्युदासुतमूलादनुशोषय. यद्विष्णोश्च नोद्वेष्टि अघायुर्यस्य न सपात् सुनेपैष्टामिवाक्षामं तं प्रत्यस्य स्वमृत्यवे. यस्य सपत्ना सपतो यस्य स्वामी सपतिनः ब्रह्मा च तत्क्रुद्धस्य पात सर्वतद्गृध्यदास्पदं. सबन्धस्य सबन्धस्य यो अस्मान् अभिदासति तस्य त्वां भीं दुदिष्टाय पदविस्फुरयतच्चिरः. अभिप्रेहि सहस्राक्षं वित्वासु शपथं ददे शत्रूनन्विच्यति कृत्ये विर्गवतो गृहान्. परिणोरुग्धास्य पदान् दहनाग्निनिवाहृतं शत्रूनेवाभितो जहिः दिव्यवृक्षामिवासनिः. शत्रून्मे प्रोदशपथान् कृत्यस्य सुहृदोऽश्रुवान् जिह्माश्लक्ष्णाच्च दुर्हृदः समिद्धं जातवेदसम्. असम्पत्नं पुरस्तानः शिवं दक्षिणता स्पृधि अभयं सततं पश्चात् भद्रमुत्रतो गृहे. परेः कृत्ये मधिष्ठा विद्धस्येव पदन्नया मृगास्याहि मृगारिः प्रणत्वा निष्कर्तुमर्पति. अभ्यक्तक्ता स्वलङ्कृता सर्वन्नो दुरितं वः जानिदश्चैव कृत्यानां कतॄनून् पापचेतसः. यदा हन्ति पुरासीनं तथैवेश्य सुकृन्नरः तदा त्वय युजा वयं निकृत्मा सस्नुजङ्गमम्. उत्तिष्ठैव परेहितो अज्ञाते किमिहेच्छसि ग्रीवस्ते कृत्ये पादो च विकृष्णाय मे विद्रव. स्वया सस्सन्ति नोऽसयो विद्मजैव पुरुंषिते तस्यैनिकृत्मसंयुग्रे यदनो जीवया स्थिरीन्. मत्स्योच्चिषोद्भुपदं मोदकिञ्चाचिष्पदं मज्ञातिनं जानान् पूर्वान्नवेशि प्रतिवेशिनौ. शत्रुयाता प्रहितासि मां यो नापि यथा यतः ततस्तदा त्वनुदतो योऽयमन्तर्मही स्थितः. एवं त्वन्निकृतास्माभिः ब्रह्मणा देवि सरसः यथैवमस्मृतो गत्वा पापादिनेव नो जहि. यदा विद्युत्ततो वृक्षः आमूलादनुशिष्यति एव स प्रातिष्ठ्यतो यो मे पापं चिकीर्षति. यथा प्रतिसुखो भूत्वा तमेव प्रतिधावति पापं तमेव धावतु द्वेष्टारं प्रतिगच्छतु. योनिस्वोर्णोऽस्य योनिश्चो जिगांसति देवस्तं सर्वे दुर्गन्तो ब्रह्मोर्ममान्तरम्. ऊर्ध्वमन्दं तु स्तोमः कृणुष्व रथोद्रिवः अवब्रह्मद्विषोतिः. योमो करोति प्रध्वरे योगरे यो निवेशिनी. योमे केशनके कुर्यादञ्जने दन्तधावने प्रतिसार प्रतिदाव कुमारेव पितृगृहान्. मूर्धनामेशं स्फटया पदमेशं कुले क्रुधि यद्रोह्यरुजवे मह्यमग्ने कदादियो दुर्मदास्मानसः. आबद्धेकं चोर्षिषा विद्युतन्तून् वैव्यसदस्य सततन्नयस्व
यो नोरयं दुच्चरितासो अग्रे जुहुर्मर्दसो अन्नुतं वदन्तः तेषं वपुंसश्चीषा जातवेदः शुष्कंसु वृक्षमभिसन्दः स्व अग्नयस्ये घोररूपे च विषुरूपे विनाशिनी जृम्भिता प्रतिगृह्णस्व स्वयमादाय चद्भुतं त्वमिन्द्रो यमो वरुणः त्वमापोऽग्निरदानिलः त्वं ब्रह्मचैव रुद्रस्य त्वष्टा चैव प्रजापतिः आवर्तन्तो निवर्तन्तो ऋतवः परिवत्सराः अहोरात्रास्तदाब्द्यस्य त्वं दिश प्रतिशश्च मे त्वमिन्द्रं यमं वरुणं सोममाग्निमदानिलम् अत्र हृत्या पशुस्येतानुत्पतायासि चिद्बुधं यो मोदामोदार्गभ्येसेन्द्रियसहितं निजाह्रुः कुम्भीपाकं नरकं ग्रीवबद्धा एवं पुरुषासो यमस्य कृष्णवर्णे महाद्रोवे बृहत्कन्ये महाद्भुये देवी देवी महादेवी मम शत्रून् विनाशय वेरन्ते मुखं रौद्रं नन्दमावः ज्वरं बुच्चुभयं घोरं विषन्नाशय मे ज्वरा वर्षन्तु देवी भावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि रतं देवी महासूये कृत्ये महेश्वरप्रिये शत्रोर्बलं दहित्वा वसुपुत्रान् विनाशय गट्पज्जिहिमा कृत्ये विदुमाग्निसमप्रभे हानशत्रुं श्रीशूलेन क्रुद्धस्य पिपशोणितं त्रिपाद्भस्मा प्रहरणः त्रिसररक्तलोचनः समे प्रीतो सुगन्धश्च सर्वमायापतिज्वरः ज्वरराजाय विद्महे तिरस्कराय धीमहि तन्नो श्रीपात् प्रचोदयात् रुद्रकन्नी विरूपाक्षी लम्बस्थानी महोदरी हानशत्रुशूलेन क्रुद्धस्य विपशोणितं लम्बकन्ये लम्बजिह्वे लम्बस्थानी महोदरी आदिशक्ते महाशक्ते मम शत्रुर्विनाश्यतु ब्रह्मसत्ये विष्णुसत्ये परासत्ये परापरे महामाये महाभीमे मच्छत्रुं दहसंवर भूतं गच्छ महामाये कृत्ये महेश्वरप्रिये शत्रोर्बलं भूतं गच्छ महामाये कृत्ये महेश्वरप्रिये रिपोर्बलं निहत्यासु वसुपुत्रस्य नाशय वज्रेवहृत्या विनिहन्ति कृत्ये यथा धावाग्निर्दिहते तृणानि तदा सपत्नाः समरे जिगाय भूयाश्च तन्नुसायनाशयासु व्योमनक्तं दिवासायं प्रतिच्छनो निपीयते अध्यातमिन्द्रवज्रेण द्विषन्तो शोचयामसि व्योमं द्वेष्टि जातवेदो यञ्चाहं द्वेष्टि यस्य मम सर्वस्तनाग्ने सन्दाः यञ्चाहं द्वेष्टि योचमम् ॐ शत्रुकार्यहानिकरी मम कार्यसिद्धिकरी शत्रूणाम् उद्योगविघ्नकरी मम सर्वोद्योगवश्यकरी प्रत्यङ्गिरे स्वः इति अथर्वण प्रत्यङ्गिरारुक्पारायणमहं करिष्ये।